त्रिपंचाशम संभाषणम यात्रा वर्णनम किम दर्शनमेव नासीत भवतोः आवाम दशदिनानि न आस्व उत्तर भारत प्रवासार्थम गतवन्तौ त्वं किं मम गृहं आगतवती आसीत् अहं भवत्याः गृहं द्विवारं आगतवती आसम् परं भवन्तौ न आस्ताम् कुत्र कुत्र गतवन्तौ किं किं दृष्टवन्तौ आवाम इतः वाराणसीं गत्वा विश्वनाथस्य दर्शनं कृतवन्तौ वाराणसीतः प्रयागं गतवन्तौ प्रयागतः मथुरां गतवन्तौ मथुरातः वृन्दावनं गतवन्तौ वृन्दावने गिरिजा मिलितवती वा आम वृन्दावने गिरिजा मिलितवती आवां द्वौ अपि तस्याः गृहं गतवन्तौ सायं अहं गिरिजा च आपणं गतवत्यौ मम पतिः गिरिजायाः गृहे एव आसीत् अनन्तरदिने पुनः वृन्दावनतः अयोध्यां गतवन्तौ तत्र श्रीराम मन्दिरं गत्वा पुनः वाराणसीं गतवन्तौ किमर्थं पुनः वाराणसीं गतवन्तौ मम पतिः पुनः विश्वनाथ दर्शनं कृत्वा गच्छावः इति उक्तवान् अतः पुनः वाराणसीं गत्वा आगतवन्तौ अरे महती यात्रा ननु आम् अतः दशदिनेभ्यः गृहे अव्यवस्था त्वं गमनसमये प्रसादं नय